सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येजानः यदन्नेनातिरोहति आवाहिकाभ्यः सर्वाभ्यो देवताभ्यो नमः आवाहयामि रत्नसिंहासनं समर्पयामि एतावानस्य महिमा अतोऽज्यायाविश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि पादयोः पाद्यं समर्पयामि ॐ त्रिपादोर्ध्वोदयः पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामते साशनानशने अपि आवाहिताभ्यः सर्वाभ्यो देवताभ्यो नमः हस्तयोः अर्घ्यमर्घ्यं समर्पयामि तस्मात् विराडदायत विराजो अधिपूरुषः स जातोऽत्यरिष्टत पश्चात् भूमिमथो पुरः मुखे आचमनीयं समर्पयामि కూర్చొని తీసుకొని ఇలా ప్రోక్షణ చేయండి ఓం యత్పురుషేణ హవిషా దేవాయజ్ఞమతన్వత వసంతో అస్యాసీరాజ్యం గ్రీష్మ ఇధ్మ శరద్దవిః ఆపోహిష్టామయో భువస్థానవూర్జే దధాతన మహేరణాని దక్షతే యో వశివతమో రసస్తస్య భారయతే హనః ఉషతేరివ మాతరః తస్మా అరంగమామవో యస్య క్షయారజిన్వథ आपो जनयथाचनः शुद्धोदक स्नानं समर्पयामि स्नानांगा आचमनीयं समर्पयामि ओम सप्तास्यासन् परिदयः त्रिसप्तसमिदः कृताः देवायज्ञं तन्वानाः अबध्नं पुरुषं पशुं वस्त्रार्थं पुष्पाणि समर्पयामि तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमकृतः तेन देवानजन्त साध्याऋषयश्च ये उपवीतार्थं पुष्पाणि समर्पयामि वस्त्र उपवीतानन्तरम् आचमनीयं समर्पयामि तस्मात् जज्ञात् सर्वहुतः संभृतं पृषदाज्यं पशुविस्ताविश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये दिव्यश्री परिमल गंधान् धारयामि तस्मात् जज्ञात् सर्वहुतः रुचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मात् जायत अलङ्करणार्थे